भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च विधिकण्ठाय च नमः प्रवर्तिने युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च शिवभिष्टाय च नमो मेधुष्टमाय च शुभते च नमो हस्ताय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे चायराय च नमः शीघ्रियाय च शीघ्राय च नम ऊन्याय चावस्रन्याय च नमः स्वस्याय च श्रीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय जापरजाय च नमो मध्यमाय जापकल्भाय च नमो जघन्याय च बुद्धियाय च नमः स्वोभ्याय च प्रतिशल्याय च नमो याम्याय च क्षेम्याय च नमो उर्भर्याय च